ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं गतपाठे यद्यत् पठितवन्तः तदेकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे वयं भवामः। तस्य प्रकरणस्य तत्र 32 पाठः गतपाठः अस्माकं प्रवृत्तः। तस्मिन् पाठे पदव्यवायेऽपि इति सूत्रमादाय अस्माभिः विचारः कृतः। तत्र पदेन व्यवायेऽपि णत्वं न स्यात् इति, नाम पुरतः विद्यमाने पदे यदि णत्वाय निमित्तभूतः वर्णः कश्चन वर्तते, ततः अनन्तरं किमपि अन्यत् पदं भवति, ततः अपि अनन्तरं किमपि अन्यत् यत् पदं वर्तते, तत्र तस्मिन् अन्तिमे पदे यदि नकारः अस्ति तर्हि तस्य नकारस्य णत्वं न भवति। कुतः? मध्ये पदव्यवधानात्। किञ्च तत्र माषकुम्भवापेन चतुरङ्गयोगेन इति उदाहरणद्वयम् अस्माभिः दृष्टमेव। अपि च तत्र विशिष्य माषकुम्भवापेन चतुरङ्गयोगेन इत्यत्र कुम्भरङ्ग इत्यनयोः पदत्वसम्पादनं प्रत्ययलक्षणम् आश्रित्य भवतीति अस्माभिः विचारितं। न च तत्र उत्तरपदे चापदादिविधौ प्रतिषेधः इति वार्तिकस्य प्रवृत्तिः भवति। तत्र कुतः तस्य वार्तिकस्य प्रवृत्तिः न भवति इति चेत् उत्तरखण्डस्य कार्यभाक्त्वे सत्येव प्रत्ययलक्षणनिषेधः उत्तरपदे चापदादिविधौ प्रतिषेधः इत्यनेन वार्तिकेन कर्तुं शक्यते, नान्यथा इति अस्माभिः तत्र सिद्धान्तपूर्वकं भाष्यप्रामाण्यपूर्वकं च प्रतिपादितम्। एवञ्च रम्यवीणा इत्यादौ अपि तत्र अस्माभिः समन्वयनं कृतम्। नाम अत्र पदयोः मध्ये यदि किञ्चन पदं भवति तदा एव पदव्यवायेऽपि इत्यस्य निषेधः भवति। रम्यवीणा इत्यत्र तु मध्ये यद्वि इति पदं वर्तते तत्तु द्वयोः पदयोः मध्ये नास्ति। तत्तु पुरतः तस्य पदं वर्तते, परतः तस्य टा इति विभक्तिः वर्तते, यस्य स्थाने इनादेशः कृतः भवति। अतः तत्र तु नेदं प्रवर्तते इति अस्माभिः तस्य प्रयोगस्य अपि साधुत्वविषये चिन्तनं कृतम्। एतावान् विषयः एव अस्माभिः गतपाठे विस्तरेण विचारितः। इदानीं वयम् एतत् सूत्रगतं वार्तिकं प्रति प्रविशामः। एवञ्च 33 पाठः समासाश्रयविधिप्रकरणस्य भवत्यारब्धः। अग्रे वार्तिकम् उच्यते। अतद्धित इति व्याख्याता कथयति। अतद्धित इति अर्थात् मूले वार्तिकम् अस्ति। किम् अस्ति? अतद्धित इति वाच्यम्। कः अर्थः वार्तिकस्य? अर्थात् अतद्धिते परे, नाम तद्धित भिन्नः यदा परतः भवति, तद्धिते परे यत् पदं तेन व्यवधाने अयं निषेधः इति, न तु तद्धित परकपदेन इत्यर्थः। एवं किल?
किमुक्तवान् अतद्धिते परे यत् पदम्, एवं किल, नाम तद्धितभिन्नं परतः भवेत्, तद्धितभिन्ने परतः मध्ये यत् पदं वर्तते तेन यदि व्यवधानं कृतं भवति तर्हि तत्र तदा एव अयं निषेधः प्रवर्तते, न तु तद्धितपरकपदेन इत्यर्थः। नाम तद्धितः परः यस्मात् तद् तद्धितपरकं, तद्धितपरकं चैतत्पदं च तद्धितपरकपदं तेन तद्धितपरकपदेन इत्यर्थः। नाम तद्धितः परतः भवति यदि तर्हि तेन तर्हि तु मध्ये विद्यमानेन पदेन तत्र व्यवधानं यदि कृतं भवति तर्हि तु अयं निषेधः न प्रवर्तते इति उच्यते, एवं किल। तद्धित इत्यनेन अत्र प्रत्ययः एव गृहीतः, एवं किल। नाम तद्धितप्रत्ययः परतः यदि अस्ति ततः पूर्वं यदि किञ्चन पदं वर्तते तर्हि तत्र पदव्यवायेपि इति निषेधः न प्रवर्तते, अर्थात् ऋणत्वं भवत्येव इति। तस्य उदाहरणं दीयते, किम् आर्द्रगोमयेण इति उदाहरणं दत्तं खलु। तत्र कथयति किम्, गोः पुरीषं गोमयम् इति, गोश्च पुरीषे इति गोशब्दात् षष्ठ्यन्तात् मयट् तद्धितः, गोशब्दात् षष्ठ्यन्तात् षष्ठ्यन्तः यः गोशब्दः ततः मयट् प्रत्ययः भवति, एवं किल। मयट् प्रत्ययः अत्र तद्धितप्रत्ययः वर्तते। अग्रे कथयति तद्धितान्तप्रातिपदिकावयवत्वात् सुपोलुकु, नाम गो ङस् मयट्, मयटः मय इति अवशिष्यते, अतः तद्धितान्तत्वात् अस्य नाम ङस् इति यः आगतः तस्य लुक् भवति, एवं किल। तर्हि किम् अवशिष्यते, गोमय इति अवशिष्यते, समीचीनं। तर्हि ततः अत्र विग्रहः कथं कर्तव्यः, आर्द्रन् अग्रे कथयन्नस्ति पश्यन्तु, आर्द्रं गोमयमिति कर्मधारयः, अर्थात् आर्द्रं चैतद् गोमयञ्च इति कर्मधारयः तत्र क्रियते, एवं किल। अतः आर्द्रगोमय इति आयाति। अत्र वार्तिकस्य अभिप्रायः नाम अत्र आर्द्रमय अनयोः मध्ये गो इति पदं वर्तते खलु, तत्पदस्य व्यवधाने सति पदव्यवायेपि इति अत्र निषेधः न प्रवर्तते, नाम णत्वं भवत्येव। तत्र तृतीयाविभक्तेः एकवचने आर्द्रगोमयेण इत्येव वक्तव्यम् इति कथयति। परन्तु भवन्तः गतपाठे अस्माभिः यः सिद्धान्तः प्रतिपादितः तं सिद्धान्तं यदि स्मरन्ति तर्हि तत्र अस्माभिः किं प्रतिपादितं नाम रम्यवीणा इति प्रयोगे किं प्रतिपादितं नाम तत्र द्वयोः पदयोः मध्ये एव यदि किमपि पदं वर्तते तदा एव पदव्यवायेपि इति निषेधः प्रवर्तते, एवं किल। अत्र तु द्वयोः पदयोः मध्ये गोशब्दः नास्ति खलु, अत्र परतः वर्तते मय इति, सः कः, सः तु प्रत्ययः न तु पदम्, एवं किल। अतः तादृशशङ्कां पुरस्कृत्य अग्रे स्पष्टीकुर्वन् वर्तते, किं कथयति, यद्यपि प्रत्ययरक्षणेन अन्तर्वर्तिनीं विभक्तिम् आश्रित्य गोशब्दः मयटि पदं, नाम मयटि परतः गोशब्दस्य पदत्वं भवति अन्तर्वर्तिनीं विभक्तिम् आश्रित्य, तथापि तस्य तद्धितपरकतया नाम ततः परतः मयटिति यः वर्तते सः तद्धितप्रत्ययः वर्तते, तथापि तस्य तद्धितपरकतया तेन व्यवधाने अपि,
एवं खलु। नाम गोशब्दद्वारा व्यवधाने सत्यपि रेफात् परस्य णत्वं भवत्येव, एवं किल। गोशब्देन व्यवधाने अपि रेफात् परस्य णत्वं भवत्येव, न वा? प्रातिपदिकान्तरं विभक्तिस्थस्य यथा मयट् सहितं प्रातिपदिकम् इदानीं गोमय इति लब्धं वर्तते, एवं खलु। अग्रे कथयति, अस्मिन् प्रकरणे अट्कुप्वाङ्नुं व्यवायस्य अबाधकत्वात्। नाम तत्र अट्कुप्वाङ्नुं व्यवायस्य अबाधकत्वात्, नाम तस्य अत्र बाधः न भवति, तस्य प्रवृत्तिः भवति, एवं किल। अतः मध्ये नाम आर्द्र आर्द्र इति खलु अस्माभिः पूर्वपदं तत्र स्वीकुर्मः। आर्द्र दकारानन्तरं रेफः वर्तते। रेफः निमित्तभूतः। अतः प्रातिपदिकान्तरं विभक्तिषु इत्यनेन तत्र णत्वं भवत्येव, नाम तेनैव भवति। वार्तिकस्य अपेक्षा का इति अग्रे वक्ष्यते। अस्तु, तदेव किं कथितवान् पुनः पश्यन्तु। यद्यपि प्रत्ययलक्षणेन अन्तर्वर्तिनीं विभक्तिम् आश्रित्य गोशब्दः मैटिपदं, नाम मैटिपरतः पदत्वं वर्तते कस्य, गोशब्दस्य, तथापि तस्य तद्धितपरकतया तेन व्यवधाने अपि, नाम तद्धितप्रत्ययः परतः वर्तते इति तेन व्यवधाने सत्यपि, केन, गोशब्देन व्यवधाने सत्यपि रेफात् परस्य णत्वं भवत्येव, नाम रेफात् परः नकारः यः वर्तते तस्य णत्वं भवत्येव, एवं खलु। अस्मिन् प्रकरणे नाम अत्र णत्वप्रकरणे अट्कुवाङ्नुं व्यवायस्य अबाधकत्वात्, नाम तस्य बाधः न भवति, तस्य तत्र अनुवर्तनं वर्तते अस्मिन् प्रसङ्गे। अस्तु, एकः विचारः अयम् उक्तः, नाम प्रकारान्तरेणापि एवमपि नाम णत्वं भवत्येव, णत्वस्य बाधः नास्ति इति एतावता उक्तम्। अग्रे किं कथयति द्वितीयम् उदाहरणं दृष्ट्वा अग्रे गच्छामः। शुष्कगोमयेण इति षात्परस्य इदम् उदाहरणं। तर्हि अत्रापि गोमयशब्दस्तु पूर्वं यथा साधितः तद्वदेव गोश्च पुरीष इत्यनेन मयट् प्रत्ययः, ततः शुष्कञ्चैतद् गोमयञ्च इति। तर्हि तत्रापि तदेव यद्वार्तिकमारब्धं तेन वार्तिकेन अत्र णत्वं भवेत्, अतद्धित इति वाच्यम् इति खलु उक्तं। नाम अतद्धिते एव अयं निषेधः, कः, पदव्यवायेपि। अत्र तु तद्धितपरकत्वं वर्तते, अतः गोशब्देन व्यवाये सत्यपि तत्र णत्वं भवेदेव इति। अतः शुष्कगोमयेण इति वक्तव्यम् इति। अग्रे किम् उच्यते पश्यन्तु। भाष्ये तु पदान्तस्य इति पूर्वसूत्रात् पदग्रहणानुवृत्तिम् अभिप्रेत्य पदे परतः पदेन व्यवायेणत्वं न इत्याश्रित्य वार्तिकमिदं प्रत्याख्यातं। भाष्ये अस्य प्रत्याख्यानं कृतं वर्तते, एवं किल। नाम पदान्तस्य इत्यतः इति पूर्वसूत्रं यद् वर्तते ततः पदग्रहणानुवृत्तिम् अभिप्रेत्य, नाम ततः पदस्य अनुवृत्तिः स्वीक्रियते। पदे परतः पदेन व्यवाये, तद् अस्माभिः पूर्वं गतपाठे रम्यवीणा इत्यत्र पठितमासीत् खलु। पश्यन्तु तत्र विचारं, पश्यन्तु पूर्वम् एकं पुटं पूर्वं गच्छन्ति, यदि एकस्मात् पुटात् पूर्वं गच्छन्ति, तत्र ह्यः एव पठितः विचारः अस्माभिः। न चैवं सति रम्यवीणा इत्यत्र वि इति उत्तरखण्डस्य कार्यभाक्त्वाभावात् उत्तरपदत्यजापदादिविधौ इति प्रत्ययलक्षणनिषेधस्य प्रवृत्तौ
पदत्ति विभक्त्याश्रयणेन पदत्वात् पदव्यवायेऽपि इति णत्वनिषेधः स्यादिति वाच्यं। पदे परे यत् पदं तेन व्यवायेणत्वं न इत्यस्यैव भाष्यसम्मतत्वात् तच्च अनुपदमेव स्पष्टीभविष्यति इति उक्तवान् खलु। नाम अग्रे स्पष्टीभविष्यति। तर्हि सा स्पष्टता अत्र क्रियमाणा वर्तते। तस्याः यत्पूर्वम् उक्तं तच्च अनुपदमेव स्पष्टीभविष्यति, तस्याः पङ्क्तेः समन्वयनम् अत्र वर्तते, अथवा स्पष्टीकरणम् अत्र वर्तते। किं पश्यन्तु, भाष्ये तु पदान्तस्य इति पूर्वसूत्रात् पदग्रहणानुवृत्तिम् अभिप्रेत्य, नाम ततः पदग्रहणस्य अनुवर्तनं क्रियते। अतः तत्र एवम् अर्थः क्रियते, पदे परतः पदेन व्यवायेणत्वं न इत्याश्रित्य वार्तिकमिदं प्रत्याख्यातं। नाम अस्य वार्तिकस्य तत्र अपेक्षा नास्ति। कुतः? यतः अत्र पदपरकत्वं नास्ति खलु, मय इति वर्तते। यदि प्रत्ययपरतः अपि मध्ये व्यवधानं स्यात्, नाम पदेन व्यवधानं परिगण्येत, तर्हि तु रम्यवीणा इत्यत्रापि णत्वं न स्यात्, रम्यविना इत्येव स्यात्, परन्तु प्रयोगः रम्यवीणा इति अपेक्षितः। आम्, वार्तिकेन यदर्थम् णत्वम् आरभ्य यदर्थम् अत्र नियमः क्रियमाणः वर्तते, अतद्धिरिति वाच्यं। किमर्थं क्रियमाणः वर्तते? गोमयेण, शुष्कगोमयेण इत्यादिषु णत्वं भवतु, तत्तु प्रातिपदिकान्तरं विभक्तेषु इत्यनेनापि सिद्ध्यति। कुतः? यतः गोमय इति तद्धितप्रत्ययान्तं प्रातिपदिकम् इदानीं सम्पद्यते, तस्य कृतद्धितसमासाश्च इत्यनेन खलु प्रातिपदिकसंज्ञा क्रियते। अतः नास्य वार्तिकस्य अपेक्षा इति भाष्यकारेण तत्र खण्डितं वर्तते, प्रत्याख्यानम् अस्य वार्तिकस्य कृतं वर्तते। एवं किल? मन्ये एषः विषयः भवतां स्पष्टः जातः स्यात् इति भावयामि। समीचीनम्। इदानीं षष्ठाध्यायस्य प्रथमपादं प्रविशति। कः ग्रन्थकारः? तत्र षष्ठाध्यायस्य प्रथमे पादे समासान् आश्रित्य ये केचन विधयः उक्ताः वर्तन्ते, तत्र यद्यपि प्राधान्येन अत्र सुड् विधिविषये एव, सुट् इति आगमः यः वर्तते तद्विधिविषये एव इदानीम् अग्रे प्रकरणान्तं यावत् चिन्तनं करिष्यते। अतः तत्र कथयति व्याख्याता। किं पश्यन्तु, अथ सुट्कात् पूर्वः इति सूत्रं वर्तते खलु। षष्ठाध्यायस्य प्रथमपादे एव वर्तते सुट् प्रकरणं। तत्र 31+100 सूत्रं सुट्कात् पूर्वः सम्परिभ्यां करोतु भूषणे इत्यादीनि अग्रे यानि सूत्राणि वर्तन्ते। इतः सुट्कात् पूर्वः इत्यतः आरभ्य पारस्करप्रभृतीनि च संज्ञायाम् अस्य प्रकरणस्यापि अन्तिमं सूत्रं तदेव। अत्रापि पारस्करप्रभृतीनि च संज्ञायाम् इति सूत्रम् अन्तिमं सूत्रम् अस्माभिः पठिष्यते। अतः कथं तत्र सूत्राणि भवन्ति? सुट्कात् पूर्वः सम्परिभ्यां करोतु भूषणे इति तु अन्यत्र पठ्यते, समवाये च इत्यपि अन्यत्र पठ्यते, उपात् प्रति यत्न वैकृतवाक्याध्याहारेषु इत्यपि अन्यत्र पठ्यते, किरतौ लवने हिंसायां प्रत्ययश्च अपाच्चतुष्पाच्छकुनिष्वालेखने इत्यपि अन्यत्र पठ्यते। कुस्तुम्बुरूणि जातिः, अग्रिमं सूत्रं किं पठनीयं? कुस्तुम्बुरूणि जातिः। ततः क्रमेण अपरस्पराः क्रियासातत्ये गोष्पदं सेवितप्रमाणेषु आस्पदं प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्के वस्करः अपस्करोर्धाङ्गं विष्किरश्शकुनो वा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कषश्चकषेः प्रस्कण्व हरिश्चन्द्रावृषि
मस्करमस्करिणो वेणुपरिव्राजकयोः कास्ति राजस्तुन्दे नगरे पारस्करप्रभृतीनि च संज्ञायाम् इति कुस्तुम्बुरूणि जातिः कुस्तुम्बुरूणिजातिः इत्यस्मात् सूत्रादारभ्य अस्माभिः पारस्करप्रभृतीनि संज्ञायाम् इति सूत्रं यावत् इदानीम् अग्रे सुट् व्यवस्था या उक्ता वर्तते सा सुट् व्यवस्था सुडागमव्यवस्था द्रष्टव्या वर्तते। समासानाम् आश्रयम् एषा सुडागमव्यवस्था भजते इति कृत्वा अत्र प्रकरणे एतत् सुट् विषये चर्चा क्रियमाणा वर्तते। समीचीनं भवतु। तर्हि वयं तत्र किमुक्तवान् व्याख्याता? आम्, अथ सुट्कात् पूर्वः इत्यतः सुडित्यनुवृत्तौ कतिचित् सूत्राणि व्याख्यातुम् उपक्रमते, नाम व्याख्यातुम् आरभते इति। उपक्रमः आरम्भः इत्यर्थः। कुस्तुम्बुरूणिजातिः इति। कुस्तुम्बुरूणि कुस्तुम्बूरूणि प्रथमाविभक्ते बहुवचनं वर्तते। किं? कुस्तुम्बुरूणि। कुस्तुम्बुरु कुस्तुम्बुरुणी कुस्तुम्बुरूणि एवं किल? अस्तु। जातिः इति प्रथमान्तम्। तत्र सुट्कात् पूर्वः इत्यतः सुट् अनुवर्तते। संहितायाम् अधिकारस्तु वर्तते एव। अत्रेति मूले उक्तं किमुक्तम्? अत्र सुण्निपात्यते। सन्धिवशात् यरोनुनासिकेनुनासिको वा टकारस्य तत्र णकारः श्रुतः एवं किल? सुण्निपात्यते नाम सुट् निपात्यते इत्यर्थः। कुस्तुम्बुरुः धान्याकम् इति एवं किल? नाम कुस्तुम्बुरु इति शब्दः यः वर्तते तत्र मध्ये सुट् निपात्यते इत्यर्थः। तत्र कुतुम्बुरु इति स्थितौ तद् कुस्तुम्बुरूणिजातिः इत्यनेन सूत्रेण सुडागमः भवति। तत्र नाम खाद्येषु नाम सस्येषु प्रसिद्धं सस्यम् एकं भवति, हिन्दीभाषायाम् उच्यते धनिया इति। भाषान्तरेषु कन्नडे कुतुम्बुरि इत्युच्यते। पश्यन्तु, कन्नडे सामीप्यम् अस्ति। कुतुम्बुरि नाम कुस्तुम्बुर् इत्यतः एव तत्र आगतं वर्तते। अतः नाम तद् धान्याकविशेषः एव अयं वर्तते इत्यर्थः। मूले किमुक्तं? धान्याकम् इत्युक्तम् एवं किल? धान्याकं किं भवति? धान्यं तु ज्ञायते किल? कुतः तत्र स्त्रीलिङ्गे कश्चन विशेषः? नाम धान्यविशेषः एव इति। यतः तस्यापि बीजानि लभ्यन्ते किल? धान्यम् अकति सादृश्यत्वेन प्राप्नोति धन्याकम् इति हेमचन्द्रः। तद् धान्यविशेषः एव अत्र धान्याकशब्देन विवक्षितः केन ग्रन्थकारेण। भवतु। एवं तर्हि अत्र सुटः निपातनं क्रियते। तर्हि कुतुम्बुरु अनयोः मध्ये सकारः सुटः स इति अवशिष्यते। कुस्तुम्बुरु इति लभ्यते। सुसस्य ऋत्विसर्गे सति कुस्तुम्बुरुः इति लभ्यते। एवं किल? तदनन्तरं क्लीबम् अतन्त्रम् इति कथयति। नाम तत्र
कुस्तुम्बुरुणि इति यः नपुंसकलिङ्गे यः प्रयोगः कृतः वर्तते, यत् नाम तत् अतन्त्रं वर्तते, नाम प्रधानं नास्ति इत्यर्थः। नाम नपुंसकलिङ्गे एव अयं प्रयोगः भवति इति नास्ति इति। अतः एव तत्र कुस्तुम्बुरुः इति पुल्लिङ्गे अपि उदाहृतवान् कः ग्रन्थकारः। तत्र बहु नाम नपुंसकलिङ्गे बहुवचने अपि वक्तुं शक्यते, किमपि विशेषणं तत्र दातव्यं। कुस्तुम्बुरूणि बीजानि अथवा कुस्तुम्बुरूणि फलानि, एवं रीत्यापि नपुंसकलिङ्गे अपि अयं प्रयोगः भवति, पुल्लिङ्गे अपि भवति। नाम क्लीबम् अत्र अतन्त्रं वर्तते, नाम नपुंसकलिङ्गत्वेन एव यत्र नाम निर्देशः पदस्य दत्तः सः अप्रधानः। नाम नपुंसकलिङ्गे एव अत्र प्रयोगः भवति इति नास्ति। कुतः? तद् लक्ष्यानुसारेण, लक्ष्याणि च पुल्लिङ्गे अपि दृश्यन्ते, अतः अतन्त्रम् इत्युच्यते इत्यर्थः। जातिः किं जातौ इत्युक्तं किल, जातित्वे गम्यमाने एव तत्र सुटः निपातनं व्याख्यात्रा उच्यते खलु, पश्यन्तु। जातिविशेषे वाच्ये कुस्तुम्बुरु शब्दः ससुट्को निपात्यते इत्यर्थः। अग्रे कुस्तुम्बुरुर्धान्याकम् इति, नाम गुल्मविशेषे प्रसिद्धः। गुल्मः नाम क्षुपविशेषः, एवं खलु। तादृश क्षुपविशेषे अयं शब्दः प्रसिद्धः वर्तते इत्यर्थः। क्लीबम् अतन्त्रमिति नाम अविवक्षितम् इत्यर्थः। वचनमपि अतन्त्रमिति बोध्यं। व्याख्याता कथयति, नाम वचनमपि मुख्यं नास्ति, एकवचने अपि भवितुम् अर्हति, बहुवचने एव प्रयोगः इति न। तत्तु सामान्येन निर्देशः वर्तते, तस्य निर्देशस्य प्राधान्यं नास्ति, नाम अतन्त्रत्वं वर्तते। कस्य? कुस्तुम्बुरूणि इत्यस्य। कथं ज्ञायते? प्रयोगान् दृष्ट्वा ज्ञायते इत्यर्थः। अग्रे उच्यते जातिः किं कुस्तुम्बुरूणि इति कथयति। धान्याकजातिवाचकत्वाभावात् न सुडिति भावः। तदा किं रूपं? कुतुम्बुरूणि। तर्हि सुट् न भविष्यति। तुम्बुरु अनयोः मध्ये सुट् न भविष्यति, ससुट्कत्वम् अस्य न भविष्यति। अतः कुतुम्बुरूणि इत्येव भविष्यति। तर्हि अर्थः कः? तदाह किमाह? कुत्सितानि तिन्दुकीफलानि इत्यर्थः। एवं खलु। नाम कुत्सितानि तिन्दुकीफलानि, नाम फलविशेषः यः एकः भवति, सः फलविशेषः अत्र तर्हि कुतुम्बुरुशब्देन ग्राह्यः। स च फलविशेषः तिन्दुकीफलं भवति तत्। अतः सुट्रहितस्य तत्र अर्थान्तरं भवति। कथयति तुम्बुरुशब्दस्य तिन्दुकवाचकत्वे कोशः मृग्यः। नाम एकं फलं वर्तते, तस्य नाम भवति तिन्दुकम् इति। तस्य तिन्दुक इति शब्दस्य तुम्बुरु इत्यपि पर्यायशब्दः भवति वा इति एतदर्थं कोशः द्रष्टव्यः इति कथयति। तिन्दुकशब्दस्तु तिन्दुक इति यत् फलं वर्तते तत् फलं किम् इत्यपि द्रष्टव्यम्। एवं किल। कुत्सितानि तिन्दुकीफलानि, तिन्दुकी इति फलं यद् वर्तते तत् कस्मै फलाय तद्व्यवहारः, तदर्थमपि एकवारं तदेव कोशाः एव द्रष्टव्याः। तिन्दुकम् अस्मिन् विषये एकवारं सकृत् पश्यामः कोशं। तिन्दुकशब्दविषये किमपि कथयति वा? अथ तिन्दुकी, तिन्दुकम् अस्ति,
कर्षपरिमाणम् इति वैद्यकपरिभाषा नैव। तिन्दुकिः अस्ति। तिन्दुकः इत्येव अर्थः कृतः। तिन्दुः इत्यपि वर्तते। तिन्दुकवृक्षः, तस्य फलं तिन्दुकीफलम् इति वर्तते। अस्तु, सद्यः मम अस्य फलस्य परिचयः स्यात्, परन्तु एतेन नाम्ना किं फलं ग्राह्यं तत्तु द्रष्टव्यम्। अस्तु, तद्विषये एव कथयति किं? कदाचित् आयुर्वेदादिषु यदि अस्य विवरणं लभ्येत तर्हि तत्रापि वयं द्रष्टुं शक्नुमः। भवतु नाम। तर्हि किं कथयति नाम, तुम्बुरुशब्दस्य तिन्दुकवाचकत्वे कोशः मृग्यः इति यद्मूले उक्तवान् किं कुत्सितानि तिन्दुकीफलानि इत्यर्थः तत्र एवं किल। अतः नाम जातौ गम्यमाने एव तत्र एवं रीत्या सुडागमः कर्तव्यः इति। कुत्सितानि कुत्सितानि तुम्बुरूणि कुतुम्बुरूणि इत्यत्र तु कुत्सितानि तिन्दुकीफलानि इत्यर्थः भवति। तत्र जातित्वं न गम्यते इति। तत्र तु कुत्सितार्थः तत्र विवक्षितः इत्यर्थः। तत्रापि कस्य? तिन्दुकफलानाम् इत्यर्थः इति एतस्य अभिप्रायः। तत्र हिन्दीटीकाकारः कथयति खराब तेन्दू का फल। तर्हि तेन्दू किं भवति इति तु द्रष्टव्यम्। अस्तु, भवत्सु यदि जानीयुः तर्हि तस्य फलस्य परिचयः भवितुम् अर्हति। यद्यपि तिन्दुकीफलं यदि किमपि वर्तते तर्हि तस्यापि जातित्वं स्यादेव खलु, परन्तु अत्र कुत्सितत्वं विवक्षितम् इति कृत्वा तत्र जातित्वस्य अपाकरणं भवति। कुत्सितत्वार्थः तत्र विवक्षितः भवति इति विवक्षया अत्र सुडागमः न भवति। जातित्वे गम्यमाने एव तत्र सुडागमः भवति। कुस्तुम्बुरुः धान्याकम् इत्यादिषु भवतु इति एतावान् विशेषः अस्मिन् सूत्रे। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठ्यते। अग्रिमं सूत्रं वर्तते अपरस्पराः क्रियासातत्ये इति। इति अस्ति प्रयोगः। कः अर्थः? आदौ तु पदपरिचयः प्राप्तव्यः। अपरस्पराः इति प्रथमाविभक्तेः बहुवचनान्तः प्रयोगः, बहुवचनान्तं पदं। क्रियायाः सातत्यं क्रियासातत्यं तस्मिन् क्रियासातत्ये षष्ठी तत्पुरुषो भवति। सुट् इति अनुवर्तते। सुट्कात् पूर्वः संहितायाम् इति च। अस्तु, किं कथयति व्याख्याता? स्पष्टम् इत्येव कथयति, किमपि न कथयति। अस्तु, वयमग्रे पश्यामः। मूले किमपि उक्तं सुण् निपात्यते, नाम सुटः निपातनं भवति अत्र। उदाह्रियते कस्मिन्? अपरस्पराः इत्यस्मिन् शब्दे। परन्तु कदा? क्रियायाः सातत्यं नाम नैरन्तर्यं यदा गम्यमानं भवति तदा। अतः किमुच्यते? अपरस्पराः सार्थाः गच्छन्ति। समानः अर्थः येषां ते सार्थाः, नाम तदेव ये क्रयविक्रयणादिव्यापारपरकं कर्म कुर्वन्ति ते अपरस्पराः गच्छन्ति इत्यर्थः। कः अर्थः? सततम् अविच्छेदेन गच्छन्ति इत्यर्थः। एवं किल? वा न वा? अपरे च परे च एवं विग्रहः कर्तव्यः। द्वन्द्वसमासः प्रातिपदिकसंज्ञा सुबुलुक् अपर पर इति अवशिष्यते। अपर पर इत्यनयोः मध्ये तत्र सुटः आगमः भवति। अतः अपर स पर अपरस्पर इत्यस्मात् शब्दात्
प्रथमाविभक्तेः बहुवचने अपरस्पराः इति रूपं सिद्धं भवति। अतः अत्र क्रियासातत्ये गम्यमाने अपरस्पराः क्रियासातत्ये इत्यनेन सुट् अस्माभिः दृष्टः। समीचीनं। यत्र तु क्रियासातत्यं नास्ति तत्र किमपि कथयति किं क्रिया इति किम् अपरपराः गच्छन्ति इति, अपरे च परे च सकृदेव गच्छन्ति इत्यर्थः इति। नाम यदि क्रियासातत्ये गम्यमाने एव सुट् अस्ति, नैरन्तर्यया क्रिया जायमाना भवति इत्यर्थः। परन्तु या क्रिया पुनः पुनः नैरन्तर्येण वा न जायते, सकृदेव जायते, तत्र तु सुट् न भवति। अपरपराः गच्छन्ति इति तत्र सुट् न भवति। कोऽर्थः? नाम सकृदेव गच्छन्ति, अपरे च परे च सकृदेव गच्छन्ति, नाम एकवारमेव क्रियां कुर्वन्ति, तत्र सातत्यं नास्ति। पुनः गमनम् अतः ततः तत्र गमनं, ततः तत्र गमनम् इति एतादृशी विवक्षा यदा न भवति, नाम क्रियासातत्यं यत्र न भवति तत्र तु सुडागमः न भवति, तत्र तु अपरपराः इत्येव प्रयोगः। क्रियासातत्ये गम्यमाने एव अपरस्पराः इति प्रयोगः इत्यर्थः। एवं किल? एतावान् विशेषः अस्मिन् सूत्रे वर्तते। ततः अग्रे आगच्छामः। अग्रिमं सूत्रं भवति गोष्पदं सेवितासेवितप्रमाणेषु इति। अत्र गोष्पदम् इति प्रथमान्तं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते। ततश्च सेवितासेवितप्रमाणेषु इति सप्तमीविभक्तेः बहुवचनान्तं वर्तते। सेवितञ्च असेवितञ्च प्रमाणञ्च सेवितासेविताप्रमाणानि तेषु सेवितासेविताप्रमाणेषु। सुट्कात् पूर्वः इत्यतः सुटन् वर्तते, संहितायाम् इत्यस्य अधिकारः वर्तते एव। कः सूत्रार्थः? सुट् सस्य षत्वञ्च निपात्यते इति। व्याख्याता किं कथयति? असेविते गोष्पदशब्दस्य वृत्त्यसम्भवात् नै पूर्वकमुदाहरति नैव। अयमपि अग्रे एव आरब्धवान्। सूत्रार्थः अस्माभिः कर्तव्यः। कः सूत्रार्थः कर्तव्यः? पश्यन्तु। गोष्पदमिति सुट् निपात्यते खलु, नाम गोष्पदमिति पदे सुट् निपात्यते, षत्वञ्च तस्य भवति, एवं खलु। कदा? सेविते असेविते प्रमाणे च विषये इति, नाम विषयसप्तमी अत्र वर्तते। सेवितः विषयः गम्यमानः स्यात्, अथवा असेवितः विषयः गम्यमानः स्यात्, अथवा प्रमाणाख्यः विषयः वा तत्र गम्यमानः स्यात्, एवं किल? तदैव किम् अत्र गोष्पद इति शब्दे सुडागमः निपात्यते। एतत् विषयत्रयं यदि नास्ति गम्यमानम्, अथवा एतद् विषयत्रयप्रसङ्गः यत्र नास्ति तत्र तु सुट् न भवति इति वक्ष्यते, अग्रे एव वक्ष्यते। किं कथयति मूले? आदौ गोष्पदः इति उदाहरणं साधयति। व्याख्याता तु तत्र असेवितस्यैव उदाहरणं प्रस्तौति। अस्तु, वयं मूले उदाहरणं यदारब्धं तद्विषये चिन्तनं कुर्मः। किमुक्तं? गावः पद्यन्ते अस्मिन् देशे, सः गोभिः सेवितः गोष्पदः इति। नाम यस्मिन् देशे गावः पद्यन्ते, पदगतौ, एवं खलु, नाम गच्छन्ति, सः गोभिः सेवितः देशः, गोष्पदः देशः भवति, एवं खलु। तर्हि गावः पद्यन्ते यस्मिन् देशे इति तत्र नाम अस्य विग्रहः अर्थः वा उक्तः केन?
व्याख्यात्रा ग्रन्थकारेण, एवं खलु। अतः अत्र गोः पदम् इति लौकिकविग्रहः भवति। अथवा तदेव गावः पद्यन्ते अस्मिन् देशे इति विग्रहः कृतः खलु। नाम बहुव्रीहिः इति भासते खलु अत्र। तर्हि गावः पद्यन्ते इति यदि विग्रहः कर्तव्यः अत्र, तर्हि विग्रहस्तु भाति यत् बहुव्रीहौ वर्तते। तर्हि बहुव्रीहिः सत्यम्। इदमर्थकथनम् अस्माभिः तु अत्र गोः पदं यस्मिन् देशे इति विग्रहः कर्तुं शक्यते। तर्हि तत्र व्यधिकरणबहुव्रीहिः आश्रयणीयः भवति। यदि बहुव्रीहिः कर्तव्यः तर्हि गो पद अनयोः मध्ये तत्र समासः भवेत्। परन्तु तत्र अन्यस्तु तत्र षष्ठीतत्पुरुषसमासम् आश्रयते कश्चन अन्यः व्याख्याता। षष्ठीतत्पुरुषः यदि आश्रितः तर्हि देशार्थः कथं गच्छेत्? पदार्थः एव तत्र गच्छेत् खलु। नाम तस्याः पदं यद् वर्तते, पादः यः वर्तते, सः एव अर्थः गच्छेत् इति मम भाति। अस्तु, तर्हि समासः यदि स्वीकृतः गोः पदं यस्मिन् देशे, परन्तु यस्मिन् देशे गोः पदं यस्मिन् इति यदि एवं षष्ठ्यन्ततया अपि विगृहीतं तर्हि तु व्यधिकरणबहुव्रीहिः वक्तव्यः स्यात् इति मम भाति। यतः षष्ठीतत्पुरुषसमासे स्वीकृते तु तत्र देशार्थः न गम्येत। अथवा षष्ठीतत्पुरुषः अत्र स्वीकर्तव्यः तर्हि निपातनवशात् एव अत्र षष्ठीतत्पुरुषेणापि देशार्थः गमनीयः इति वा समन्वयनं कर्तव्यम्। अस्तु, तर्हि गोपद इति लभ्यते समासः प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं विधाय। गोपद इत्यवस्थायां तत्र एतेन सूत्रेण तदेव गोपद इत्यत्र मध्ये सुडागमः निपात्यते। गो स पद, तस्य षत्वमपि एतेनैव निपात्यते, एवं किल। सुट् सस्य षत्वञ्च निपात्यते इति उक्तं खलु। अतः गोष् पद, सुसस्य ऋत्वविसर्गे सति गोष्पदः कः एषः देशः इति, एवं खलु। नाम गोभिः सेवितः अयं देशः। सेवितः नाम ताः अत्र आगताः, अथवा ते गावः अत्र आगताः, तैः अत्र चरणं कृतं, भ्रमणं कृतम्, एवं खलु। अतः अयं देशः गोष्पदः देशः इति अस्माभिः वक्तुं शक्यते। इति तु सेवितार्थे सुटः निपातनस्य उदाहरणम्। इदानीम् असेवितार्थे सुटः गोपदस्य उदाहरणं किम्? अगोष्पदान्यरण्यानि इति। तत्र व्याख्याता कथयति असेविते गोष्पदशब्दस्य वृत्तिसम्भवात् नञ्पूर्वकम् उदाहरति इति। नाम गोशब्दः यः वर्तते सः असेविते कथं भवितुम् अर्हति? यदि गोष्पद इति शब्दं कथयामः तर्हि असेवितार्थः तत्र कथं भवितुम् अर्हति? न भवितुं खलु अर्हति। अतः नया तत्र समासः कर्तव्यः एव। अतः नञ्पूर्वकत्वमेव तत्र उदाहरणं करोति। असेविते गोष्पदशब्दस्य वृत्तिः न भवति, वर्तनं न भवति इत्यर्थः। अतः नञ्पूर्वकम् उदाहरति इति अभिप्रायः। अतः अगोष्पदानि अरण्यानि इति उदाहरणं दत्तम्, एवं किल। नाम तदेव इमानि अत एव असेवितार्थः गम्यते। यदि नयं पुरस्कृत्य तत्र वयं
प्रयोगं कुर्मः। नाम इमानि अरण्यानि सन्ति, तानि अरण्यानि गोष्पदानि न सन्ति इति। अतः एतादृश असेवितार्थे गम्यमाने अपि अत्र सुडागमः बोध्यः अथवा सुड्विधानं बोध्यम्। एवं किल समासादि सर्वं पूर्ववत् चिन्तनीयम्। नया समासे तु न गोष्पदानि अगोष्पदानि इति विग्रहः स्पष्टः एव। नाम इमानि अतीव क्लिष्टानि अरण्यानि वर्तन्ते, अत्र गवां गमनं न भवति इति। यतः हिंस्राः प्राणिनः तत्र भवन्ति, अतः कृत्वा इमाः गावः न तत्र यान्ति इत्यर्थः। एवं खलु। इदानीं तृतीयः अर्थः वर्तते प्रमाणार्थः। तत्र किमुच्यते? गोष्पदमात्रं क्षेत्रम् इति। तत्र प्रमाणं वर्तते, नाम तदेव अग्रे कथयति व्याख्याता, क्षेत्रस्य अल्पप्रमाणत्वम् अनेन ज्ञाप्यते इति। अतः गोष्पदात् क्षेत्रस्य आधिक्येऽपि न क्षतिः इति। नाम तत्र क्षेत्रस्य अल्पप्रमाणम् अनेन ज्ञाप्यते। नाम क्षेत्रं यद्यपि गोः क्षेत्रं नाम कृषिक्षेत्रम् इत्यपि तत्र अवगन्तुं शक्यते, अथवा कृषिक्षेत्रं यद् वर्तते तस्य लघ्वाकारविवक्षा अपि एतेन प्रयोगेण अत्र अवगन्तुं एतेन प्रयोगेण तत्र कर्तुं शक्या सा विवक्षा अपि। यद्यपि कृषिक्षेत्रं यत्र धान्यानि उप्यन्ते तत् तावल्लघु भवति वा? नाम गोः खुरुतुल्यता एव यस्य स्यात् इति तु न भवति खलु। नाम तदेव अत्र लक्षणया वा अथवा प्रसङ्गानुरोधेन, नाम तस्य क्षेत्रस्य आकारः, परिमाणं वा किञ्चित् प्रमाणं वा तस्य लघु वर्तते इति विवक्षा अत्र क्रियते। एवं किल। तदेव कथयति, क्षेत्रस्य अल्पप्रमाणत्वम् अनेन ज्ञाप्यते, अतः गोष्पदात् क्षेत्रस्य आधिक्येऽपि न क्षतिः इति कथयति। नाम प्रमाणमेव खलु कथनीयं। तत्र प्रमाणं तु न्यूनमपि भवितुमर्हति, अधिकमपि भवितुमर्हति। गोष्पदप्रमाणं क्षेत्रम् इति प्रमाणं तु अधिकमपि भवितुमर्हति। नाम तत्र अधिकं प्रमाणं यदि कर्तव्यं तर्हि तु प्रमाणशब्देन अत्र परिमाणार्थः गृहीतः। अतएव किमुक्तवान्? अल्पप्रमाणत्वेन इति। अतः तस्याः नाम गोः पदं यद् वर्तते तेन प्रमाणाधिक्यमपि वक्तुं शक्यते। प्रमाणाधिक्यं तु विवक्षानुरोधेन एव। नाम एतत् क्षेत्रं यद् वर्तते तद् गोष्पदं क्षेत्रं वर्तते। नाम अत्र गोष्पदः यावान् भागः भवति अथवा यावत् क्षेत्रं भवति तावतः क्षेत्रस्य अत्र आधिक्यं वर्तते इति आधिक्यार्थे अपि तत्र प्रमाणं भवितुम् अर्हति इति कृत्वा आधिक्येपि गोष्पदशब्दस्य व्यवहारः युज्यते इति कथयति व्याख्याता। मूले तु तत्र अल्पप्रमाणत्वं वा अधिकप्रमाणत्वं वा एतादृशी चर्चा न दृश्यते। तथापि कियान् वा आकारः गोष्पदस्य भवति, नाम तस्याः पादस्य भवति अथवा खुरस्य भवति इति तत् पुरस्कृत्य अत्र क्षेत्रस्य अल्पप्रमाणत्वम् अनेन ज्ञाप्यते इति व्याख्यात्रा उक्तं तावदेव। समीचीनम् इति अर्थत्रये गोष्पदशब्दे सुटः निपातनम् अस्माभिः दृष्टं, षत्वञ्च निपात्यते इत्यपि दृष्टम्। इदानीम् अग्रे पृच्छति, प्रत्युदाहरणं दीयते। सेवित इत्यादि किं? नाम एते त्रयः अपि अर्थाः यदि न सन्ति तर्हि तु सुट् न भवति यदि तर्हि षत्वप्रसङ्गोऽपि नास्ति। तर्हि किं तदुदाहरणं यत्र एते त्रयोऽपि अर्थाः नान्तर्भवन्ति इति चेत् तद्वर्तते गोः पदं गोपदम् इति। षष्ठी तत्पुरुषसमासः तावदेव। अत्र
सेवितार्थः नास्ति, असेवितार्थोऽपि नास्ति, न च प्रमाणार्थः वर्तते। अत्र तु गोः पदविषये कथनं तावदेव। गोः पदं गोपदम् इत्येव। एवं किल। एवञ्च एतावान् विशेषः गोष्पदं सेविता सेवितप्रमाणेषु इति सूत्रे वर्तते। अग्रिमं सूत्रम् इदानीं पश्यामः। अग्रिमं सूत्रं भवति आस्पदं प्रतिष्ठायाम् इति। तत्र आस्पदमिति प्रथमान्तं पदं भवति। प्रतिष्ठायाम् इति प्रतिष्ठा इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। तत्रोच्यते नाम सुट्कातपूर्वः इत्यतः सुटनु वर्तते। संहितायाम् इति अधिकारः वर्तते एव। आत्मेति मूले उक्तम्। आत्मयापनाय स्थाने सुट् निपात्यते इति। प्रतिष्ठायां प्रतिष्ठाशब्देन अत्र विशिष्टः कश्चन अर्थः विवक्षितः। आत्मयापनाय नाम आत्मयापनार्थः अत्र विवक्षितः। तर्हि तादृशे आत्मयापनाय स्थाने आत्मयापनाय यत् स्थानं भवति तादृशविवक्षायाम् अत्र सुटः निपातनं क्रियते। कस्मिन् शब्दे? आस्पदम् इत्यस्मिन् शब्दे। आस्पदम् इत्येव उदाहरणञ्च। तत्र कथयति आत्मयापनं नाम शरीरसंरक्षणं व्याख्याता कथयति। एवं खलु। प्रतिष्ठायाम् अर्थः मूले कृतः। आत्मयापनाय स्थाने इति प्रतिष्ठायाम् इत्यस्य अर्थः। आत्मयापना च तदेव। आत्मयापनं शरीरसंरक्षणं, शरीरस्य संरक्षणम् इत्यर्थः। तदर्थं यत् स्थानं नाम शरीरसंरक्षणार्थं यत् स्थानं तस्मिन् गम्ये सुडिति अर्थः नाम सुड् भवति इत्यर्थः। किम् उदाहरणम्? आस्पदम् इति। आपद्यते अस्मिन् इति विग्रहः क्रियते आङ्पूर्वकत्वात्। पदधातोः तत्र घप्रत्ययः भवति। आपद इति सिद्ध्यति। आपद इत्यवस्थायाम् आस्पदं प्रतिष्ठायाम् इत्यनेन तत्र सुट् मध्ये आगत्य तिष्ठति। अतः आस्पद सु अं पूर्वरूपादिकं कृत्वा आस्पदम् इति भवति। एवं खलु। नाम प्रतिष्ठितं स्थानम् इत्यर्थः। नाम शरीरसंरक्षणार्थं यत् स्थानं तत् स्थानम् आस्पदं भवति इत्यर्थः। एवं खलु। अग्रे पृच्छति प्रतिष्ठायाम् इति किं? नाम यत्र आत्मयापनाय यत् स्थानं तादृशस्थानविवक्षा यत्र न भवति तत्र किं? तत्र कथयति आपदात् आपदम् इति व्याख्याता कथयति। आपदात् इति विग्रहे अव्ययीभावे आङ् मर्यादाभिभिद्योः इति वा अथवा आङ् मर्यादावचने इति वा अव्ययीभावसमासः पठितः खलु अस्माभिः। आमुक्तेः संसारः आमुक्ति इत्यादि यथा तद्वदत्रापि। अथवा विभक्त्यर्थे अपि अयं समासः भवितुम् अर्हति। अव्ययं विभक्ति इत्यादिना भवतु। कथयति किं? आपदात् इति विग्रहे अव्ययीभावे आपदम् इति भवति इत्यर्थः। कथयति अग्रे आपदापदम् इति पाठयतु। आपत् आपदम् इति पाठयतु। आपदम् इत्यस्य आपदित्यर्थः नाम आपदम् इत्यस्य आपद् इत्यर्थः भविष्यति। यत् आपदम् इति उपरि पठितं वर्तते। नाम यदि एवं पाठः मूले स्यात् क्व आपदात् इति पाठः खलु दृश्यते। यदि आपत् आपदम् इति एतादृशः पाठः मूले अस्ति तर्हि तु आपदम् इत्यस्य
आपत् इत्यर्थः भविष्यति। आपत् इति स्त्रीलिङ्गे व्यवह्रियते खलु, नाम विपत्तिः, एतादृशः अर्थः तर्हि स्यात् इति। नाम एतादृशः नाम पाठभेदः व्याख्यात्रा दृष्टः स्यात्, न ज्ञायते, तत्पाठभेदस्य एषः चर्चां कुर्वन् अस्ति। अस्तु, एवं खलु प्रयोगाः श्रूयन्ते खलु, लज्जास्पदम् इदम् अथवा गौरवास्पदम् इदं, तत्र आस्पदशब्दः एषः। तर्हि गौरवास्पदं नाम गौरवस्य आस्पदम् इदम्। आस्पदं किं नाम शरीरसंरक्षणम् उक्तं तत्र, शरीरसंरक्षणाय यत् स्थानं तद् आस्पदम् इत्युच्यते। प्रतिष्ठा इति खलु, प्रतिष्ठा नाम तदेव आत्मयापनम् अर्थात् शरीरसंरक्षणस्य विशेषः अत्र आस्पदशब्देन उपयुज्यते। तर्हि गौरवास्पदम् इत्यत्र किं नाम गौरवस्य आस्पदं नाम गौरवरूपी यत् शरीरं तस्य संरक्षणाय इदं स्थानम् इति। तत्र गौरवस्य यद्यपि भौतिकं शरीरं न स्यात्, परन्तु तत्र बौद्धिकं शरीरं तत्र कल्पनीयम्, अथवा लज्जास्पदम् इत्यादीनि उदाहरणानि कथयामः खलु, तत्र एतेन शब्देन सह सङ्गतिः कर्तव्या भवति। एवं किल, यद्यपि लोके तु वयं तादृशान् अर्थान् स्वीकुर्मः। लज्जास्पदं नाम लज्जायुक्तः विषयः एषः, गौरवास्पदं नाम गौरवयुक्तः एषः विषयः, एवं खलु। तर्हि गौरवादीनां संरक्षणस्थानं नाम का अपेक्षा, का विवक्षा तत्र भवति नाम एतेन स्वकीयेन व्यवहारेण अथवा स्वकीयेन आचरेण गौरवस्य स्थानं रक्षितं वर्तते इत्यर्थः। एवं रीत्या तादृशप्रयोगेषु समन्वयनं कर्तव्यम् इत्यर्थः। समीचीनम्। अग्रे सूत्रं वर्तते, एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रे सूत्रं वर्तते आश्चर्यमनित्ये इति। तत्र प्रथमं पदं भवति आश्चर्यं, द्वितीयं पदं भवति अनित्ये। आश्चर्यमिति प्रथमान्तं पदं भवति, अनित्ये इति सप्तम्यन्तं पदं भवति। न नित्यम् अनित्यं तस्मिन् अनित्ये नहि तत्पुरुषसमासो भवति। एवं किल। सुट्कात् पूर्वः इत्यतः सुटन् वर्तते, संहितायाम् इति अधिकारः वर्तते एव। अतः अत्र सुडागमः भवति, सुड् निपात्यते। किं कथयति? अद्भुते सुट् इति। व्याख्याता किं कथयति? अद्भुते गम्ये आङ्पूर्वकस्य चरेः सुट् नाम आङ्पूर्वकः यः अस्ति चरधातुः तस्य अद्भुतार्थे गम्यमाने सुडागमः भवति। अत्र अनित्यशब्दः अद्भुतार्थे प्रयुक्तः, एवं खलु। अतः किं कथयति? चरेराङ् इचा गुरौ इति यत् नाम आङ् उपसर्गपूर्वक चरधातुः, तस्मात् तत्र यत् प्रत्ययः क्रियते। केन? चरेराङ् इचा गुरौ, अतः आचर्य इति आयाति किल। अतः अत्र अद्भुतार्थे गम्यमाने सुट् भवति मध्ये। केन? सुट् निपात्यते। केन? आश्चर्यमनित्ये इत्यनेन। तर्हि तत्र उदाहरणं दीयते, आश्चर्यं यदि स भुञ्जीत इति। एवं खलु। इदं तु आश्चर्यमेव अस्ति। यदि कश्चन जनः कस्मिंश्चित् समये न खादेत्, तस्य नियमः अस्ति, सः इदानीम् एकादश्यां न खादिष्यति, अथवा अयं तु कदापि सायङ्काले 7 परं न खादति, तथापि सः यदि 9 अथवा 10 रात्रौ अथवा रात्रौ कदापि न खादति, मध्ये तत्र रात्रेः मध्ये 11 12 यदि भोजनं कुर्यात्, तदा तत्र वयं वक्तुं शक्नुमः आश्चर्यं नाम तत्र अद्भुतं नाम अद्भुतार्थः तत्र गम्यते। अद्भुतं सः खादति इति।
यदि स भुञ्जीत अथवा कश्चन रोगी अस्ति, मरणासन्नः अस्ति, किमपि खादति यदि, तर्हि एव जीवति, परन्तु अकस्मात् तस्य अन्तः किमपि परिवर्तनं जातम्, अतः सः खादति यदि, तदा प्रयोगः भवति आश्चर्यं यदि स भुञ्जीत इति। अथवा तादृशं किमपि वयं दृश्यं दृष्ट्वा, यद्दृष्टमस्माभिः न कल्पितं भवति, तादृशं दृष्ट्वा वयं तद् अद्भुतताम् अनुभवामः, अतः तादृशसन्दर्भे अस्य प्रयोगः भवति इत्यर्थः। व्याख्याता किं कथयति, अनित्यग्रहणम् अपनीय अद्भुत इति वक्तव्यम् इति वार्तिकम् अभिप्रेत्य आह। अद्भुते सुडिति नाम भाष्ये वार्तिकं कृतं वर्तते, किम् अनित्यग्रहणम् अपनीय अद्भुतग्रहणं कर्तव्यम् इति। अतः एव तत्र किम् उक्तवान्, अद्भुते सुट् नाम भाष्ये उक्तस्य वार्तिकस्य एवं तत्र निर्णयः अयं, स्वयं न उच्यते, अन्यथा अनित्यशब्दस्य तु अर्थः एव भिन्नः भवति खलु इति। अद्भुते सुडिति तेन आश्चर्यं नीलाः द्यौः। आश्चर्यम् अन्तरिक्षे यद् अबन्धनानि नक्षत्राणि न पतन्ति इत्यादि संग्रहः इति। नाम एते अन्येपि प्रयोगाः सिद्ध्यन्ति इत्यर्थः। नाम द्यौः नाम दिवलोकः, आश्चर्यं नीलवर्णः तत्र वर्तते, अतः नीला द्यौः आश्चर्यम्, अथवा आश्चर्यम् अन्तरिक्षे यत् अबन्धनानि नक्षत्राणि न पतन्ति, नाम नक्षत्राणि यानि सन्ति अन्तरिक्षे, तेषां बन्धनं न कृतं वर्तते, अथवा केनचन सह तानि नक्षत्राणि युक्तानि न सन्ति, अथवा केनापि गृहीतानि सन्ति इति न सन्ति, तानि तु अन्तरिक्षे एवमेव स्थितानि सन्ति, तथापि अधः न पतन्ति इति आश्चर्यम् इत्यादि संग्रहः। नाम इति एतेषां प्रयोगाणामपि तत्र संग्रहः भवति। यदा अत्र अनित्यम् इति अपाकृत्य अद्भुतार्थः यदा क्रियते उच्यते ऋषिणा, अग्रे कथयति, अनित्ये इत्यनेन कादाचित् कथया अद्भुतं लक्ष्यते इत्युक्ते तु एतन्न सिद्ध्येत् इति। अनित्ये नाम कदाचित् लभ्यते कदाचित् न लभ्यते, कः अद्भुतार्थः। अतः अनित्ये उक्ते सति तु एते प्रयोगाः कदाचित् न सिद्ध्येयुः। के प्रयोगः, आश्चर्यं नीलाः द्यौः इति, नीला द्यौः इति, अथवा आश्चर्यं यद् अबन्धनानि नक्षत्राणि, नाम एतेषां नाम क्वचिदेव तत्र सुट् स्यात् क्वचिन् न स्यात् इत्यर्थः, अनित्यता स्यात् इत्यर्थः। अतः अनित्यम् इति अपनीय अद्भुतार्थः तत्र कर्तव्यः, तेन सिद्धं भविष्यति। यत्र यत्र अद्भुतता गम्यमाना वर्तते तत्र तत्र आङः चरस्य च मध्ये सुडागमः भवति इत्यर्थः। एवं किल। प्रत्युदाहरणं दत्तम्, अनित्ये किम् आचर्यं कर्म शोभनं, नाम अनित्यशब्दस्य वस्तुतः कः ग्राह्यः, अद्भुतार्थः एव ग्राह्यः। अतः तत्र कथयति आचर्यं शोभनं कर्म नाम इत्यत्र तु तत्र सुडागमः न भवति। कुतः, यतः अत्र अद्भुततार्थः न गम्यमानः वर्तते। यत् शोभनं कर्म वर्तते तद् आचर्यं नाम तस्य आचरणं कर्तव्यम् इत्यर्थः। अतः अनित्ये इत्युक्तम्, एवं खलु। नाम अयं सुट् एतादृशे अर्थे गम्यमाने न भवति इत्यर्थः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। तत्र वर्चस्केवस्करः इत्यतः वयम् अग्रे द्रक्ष्यामः। अद्य तावत् अत्रैव वयम् अस्य पाठस्य उपसंहरणं कुर्मः। मङ्गलं भवति। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च समासाश्रयविधिप्रकरणस्य 33 पाठः एषः सिद्धः भवति, सम्पन्नतां गच्छति।